मित्राणि नमस्कारः। मणिका इति नवमकक्ष्यायाः अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं चतुर्थस्य अभ्यासस्य षष्ठं भागं पठामः। अस्मिन् अभ्यासे वयं विसर्गसन्धेः मिश्रितम् अभ्यासं कुर्मः। अधोलिखितेषु उदाहरणेषु संधिकार्यं कथं जातम् अस्ति इति एकवारं स्मरामः। प्रथमम् अस्ति मृग इति, अत्र मृगः इति संधिच्छेदः भवति। अत्र विसर्गात् पूर्वं अकारः अस्ति, विसर्गात् परे अकार भिन्नः स्वरः अपि अस्ति, अतः विसर्गस्य लोपः भवति। मृग इति विसर्गसन्धिः भवति। रामोस्ति इत्यत्र रामः अस्ति इति सन्धिच्छेदः भवति। अत्र विसर्गात् परे अवर्णः अस्ति, अतः विसर्गस्य स्थाने ओवर्णः भवति। ओकारस्य अकारस्य च स्थाने ओकारः भवति। अकारम् इति चिह्नरूपेण लिखामः। रामोऽस्ति इति सन्धिः भवति। सोऽतीव इत्यत्र सः अतीव इति सन्धिच्छेदः भवति। अत्र विसर्गात् परे अवर्णः अस्ति, अतः विसर्गस्य स्थाने ओवर्णः भवति। ओकारस्य अकारस्य च स्थाने ओकारः भवति। अकारम् इति चिह्नरूपेण लिखामः। सोऽतीव इति सन्धिः भवति। एषोऽस्मि इत्यत्र एषः अस्मि इति सन्धिच्छेदः भवति। अत्र विसर्गात् परे अवर्णः अस्ति, अतः विसर्गस्य स्थाने ओवर्णः भवति। ओकारस्य अकारस्य च स्थाने ओकारः भवति। अकारम् इति चिह्नरूपेण लिखामः। एषोऽस्मि इति सन्धिः भवति। स आगच्छति इत्यत्र सः आगच्छति इति सन्धिच्छेदः भवति। अत्र विसर्गात् पूर्वम् अवर्णः अस्ति, विसर्गात् परे आ इति स्वरः अपि अस्ति, अतः विसर्गस्य लोपः भवति। स आगच्छति इति सन्धिपदं भवति। मेघो गर्जति इत्यत्र मेघः गर्जति इति सन्धिच्छेदः भवति। अत्र विसर्गात् पूर्वम् अकारः अस्ति, विसर्गात् परे कवर्गस्य तृतीयः वर्णः ग इति अस्ति, अतः विसर्गस्य स्थाने उकारः भवति। मेघ उ गर्जति इत्यत्र गुणं कुर्मः। मेघो गर्जति इति विसर्गसन्धिः भवति। एष रहीमः इत्यत्र एषः रहीमः इति सन्धिच्छेदः भवति। अत्र विसर्गात् पूर्वम् अवर्णः अस्ति, विसर्गात् परे अन्तस्थः ऋ इति वर्णः अस्ति, अतः विसर्गस्य लोपः भवति। एष रहीमः इति सन्धिपदं भवति। लता वर्धन्ते इत्यत्र लताः वर्धन्ते इति सन्धिच्छेदः भवति। अत्र विसर्गात् पूर्वम् आकारः अस्ति, विसर्गात् परे व इति अन्तस्थः वर्णः अपि अस्ति, अतः विसर्गस्य लोपः भवति। लता वर्धन्ते इति सन्धिः भवति। वृद्धाः सन्ति इत्यत्र वृद्धाः हसन्ति इति सन्धिच्छेदः भवति। अत्र विसर्गात् पूर्वम् आकारः अस्ति, विसर्गात् परे ह इति वर्णः अपि अस्ति, अतः विसर्गस्य लोपः भवति। वृद्धा हसन्ति इति सन्धिपदं भवति। बालिका नमन्ति इत्यत्र बालिकाः नमन्ति इति सन्धिच्छेदः भवति।
अत्र विसर्गात् पूर्वं आकारः अस्ति विसर्गात् परे तवर्गस्य पञ्चमः वर्णः न इति अस्ति अतः विसर्गस्य लोपः भवति बालिका नमन्ति इति सन्धिः भवति मित्राणि एवं प्रकारेण विभिन्नैः उदाहरणैः विसर्गसन्धेः मिश्रिताभ्यासः कर्तव्यः चतुर्थस्य पाठस्य षष्ठः भागः अत्र समाप्तः भवति मिलामः अग्रिमे भागे धन्यवादः